हर हर महादेव, जय जय शिव शंभू। प्रिय भक्तों, क्या आपका जीवन धन की कमी और संघर्षों से घिरा हुआ है? क्या आप नौकरी या व्यापार में बार बार आ रही बाधाओं से परेशान हैं? तो अब चिंता करने की कोई आवश्यकता नहीं है, क्योंकि आज हम आपके लिए लेकर आए हैं देवों के देव महादेव का एक ऐसा शक्तिशाली और चमत्कारी मंत्र, जिसका जाप या श्रवण मात्र से आपकी सारी मुश्किलें दूर हो जाएंगी और आपके घर में सुख समृद्धि का वास होगा। यह मंत्र सिर्फ आज का नहीं है, बल्कि इसकी उत्पत्ति स्वयं महादेव ने की थी। पौराणिक कथाओं के अनुसार सबसे पहले भगवान शिव ने अपने 5 मुखों से नमः शिवाय मंत्र का उच्चारण किया था और इसे भगवान ब्रह्मा को प्रदान किया था। एक अन्य कथा के अनुसार सर्वप्रथम इस मंत्र का जाप भगवान विष्णु ने किया था। उन्होंने इस मंत्र का जाप कर महादेव की घोर तपस्या की, जिससे प्रसन्न होकर भगवान शिव ने उन्हें सृष्टि का पालनहार बनने का वरदान दिया। इस प्रकार यह मंत्र न केवल मोक्ष का मार्ग दिखाता है, बल्कि सांसारिक सुख और सफलता भी प्रदान करता है। भगवान भोलेनाथ, जिन्हें त्रिलोकीनाथ, नीलकंठ और भोले बाबा जैसे अनगिनत नामों से पुकारा जाता है, वे अपनी दया और करुणा के लिए जाने जाते हैं। वे सृष्टि के पालक भी हैं और संहारक भी। उनके एक नाम से ही भक्तों के सारे पाप और कष्ट दूर हो जाते हैं। उनकी शक्ति असीम है और उनका आशीर्वाद पाने वाला व्यक्ति हर संकट से आसानी से निकल जाता है। यह मंत्र सिर्फ धन दौलत पाने का जरिया नहीं है, बल्कि यह आपकी आत्मा को शुद्ध करता है, आपके मन को शांति देता है और आपको जीवन की सही दिशा दिखाता है। जब आप सच्चे मन से भगवान शिव का ध्यान करते हैं, तो वे आपकी हर पुकार सुनते हैं। उनका आशीर्वाद उन पर होता है जो श्रद्धा और भक्ति से उनका स्मरण करते हैं। तो आइए पूरी श्रद्धा और भक्ति के साथ इस दिव्य और शक्तिशाली मंत्र का 108 बार जाप करें। इस जाप से आपके जीवन में सकारात्मकता आएगी, सभी कष्टों का नाश होगा और महादेव की कृपा से आपका जीवन खुशियों और धन धान्य से भर जाएगा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। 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 ॐ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान्। मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् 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 मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव।